Namaste, my name is Rekha. My course name is Diploma in Sanskrit Bhasha. My paper is Sanskrit Speaking and Writing Skills. My topic is essay on Sri Krishna. Sri Krishna Paramatma Vishnudevasya अष्टमः अवतारः आसीत्. सः वासुदेव देवकी माता च पुत्रः. सः वृन्दावने यशोदा नन्दनकुमार च गृहे नीतवान्. श्रीकृष्णाय दुग्धं दधि नवनीतं च अतीव रोचते स्म. सः सन्दीपनी मुनिस्य गुरुकुले विद्यार्जनं कृतवान्. सुदामा श्रीकृष्णस्य प्रियमित्रः. बलराम श्रीकृष्णस्य अग्रजः. सः वृन्दावने बहुबुद्धिमान् पराक्रमी बालकः आसीत्. तस्य विविधानि लीलानि बहु पराक्रमस्य अद्भुतं सन्ति. कुरुक्षेत्रयुद्धे श्रीकृष्णः पाण्डवैः पक्षे युद्धस्य सहायं कृतवान्. सः अर्जुनस्य सारथिः अभवत्. कुरुक्षेत्रे युद्धे श्रीकृष्णः अर्जुनस्य भगवद्गीताम् उपदेशं कृतवान्. सर्वगुणसम्पन्नः श्रीकृष्णः सर्वेषां परमात्मा अस्ति. वयं भागवत ग्रन्थे श्रीकृष्णस्य लीलान् समग्रम् अपठवत्. श्रीकृष्ण भगवान् मम प्रियदेवः. ओम नमो भगवते वासुदेवाय. नमः. नमस्ते. धन्यवादः.